आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीराः नामानि कृत्वाभिवदनयदास्ते हिरण्यपात्रं मधो पूर्णं ददाति मधव्योदानीति एकदा ब्रह्मण उपहरति एकदिव्ययजमानायुस्तेजो ददाति यस्य प्रयतो भूत्वा जुह्यादाद्यमन्वहो प्रियः पञ्चदशत्यञ्च श्रीकामस्य ददञ्जपेत् सम्राजञ्च विराजञ्चाभिश्रीर्याजनो गृहे लक्ष्मीराष्ट्रस्ययामुकेतया मासगो सृजामसि सन्ततश्रीरस्तु समस्तसन्मङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु श्रीरुक्मिणीसमेत श्रीकृष्णस्वामिने नमः। पंचहारतिं दर्शयामि गोविंदा गोविंदा। रुक्मिणी समेत श्रीकृष्ण स्वामिवारिकी। ओं वेदाहमेतं पुरुषं महान्तं आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीराः नामानि कृत्वाभिवदनयदास्ते अघोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। नीराजनं दर्शयामि नीराजनान्तरं शुद्धाचमनीयं समर्पयामि। गोविन्दा गोविन्दा।